ईपीजी पाठशालायाः कृते स्वागतं व्याहरामः। मम नाम राणी लक्ष्मीनरसिंहशास्त्री इति। अहं तिरुपतिस्थ राष्ट्रीयसंस्कृतविद्यापीठे व्याकरणविभागे आचार्यरूपेण कार्यं कुर्वन् अस्मि। अहमिदानीं महाभाष्ये तृतीये आह्निके वृद्धिरादेचिति सूत्रे अन्योन्याश्रयदोषवारणम् एवं प्रत्यवयवञ्च वाक्यपरसमाप्तिः तप्रकरणप्रयोजनम् एतानि त्रीन् अंशान् अधिकृत्य अत्र प्रस्तोतुम् इच्छामि। तत्र प्रथमः अंशः भवति अन्योन्याश्रयदोषवारणम्। अत्र अन्योन्याश्रयस्य बीजं किं भवति, एवं तस्य अन्योन्याश्रयस्य प्रवृत्तिः कथं भवति, केन वार्तिकेन अत्र वार्तिकाचार्येण निरूप्यते, एवम् इतरेतराश्रयाणि कार्याणि सिद्ध्यन्ति वा न वा, न सिद्ध्यन्ति चेत् कथम्, एवं परिहारः अन्योन्याश्रयदोषपरिहारः कथं भवति, नित्यं तु सिद्धं तु नित्यशब्दत्वात् इति वार्तिकविचारः, एवं शास्त्रस्य आवश्यकतायाः निरूपणम्। अत्र आदैच्यति ऐच्यति प्रत्याहारेण तथा अजादिप्रत्याहारेषु प्रत्येकं वर्णानां संज्ञाः भवन्ति उत समुदायस्य वा, एवम् एकैकस्य संज्ञा भवति वा समुदायस्य वा इति एते विचाराः अत्र क्रियन्ते द्वितीये अंशे। तृतीयः अंशः भवति आतिथ्यत्र तप्रकरणस्य किं प्रयोजनम् इति। एते त्रयः अंशाः इदानीम् अस्मिन् पाठे अत्र प्रस्तावनार्थम् अर्हाः भवन्ति। इतः पूर्वस्मिन् पाठे कुत्वं कस्मान्न भवति इत्याशङ्क्य अत्र भसंज्ञायाः विद्यमानत्वात्, अयस्मयादीनि छन्दसि इति भसंज्ञायाः विद्यमानत्वात् कुत्वं न भवति, किन्तु संहितापाठे तावत् कुत्वं दृश्यते, तत्र जस्त्वं दृश्यते, उद्धिरादे जदेङ्गुणः इति। तत्र कथमित्याशङ्क्य उभयसंज्ञान्यपि छन्दांसि भवन्ति इति परिष्कारः कृतः। एवं तद्भावितपक्षः वा तद्भावितपक्षो वा वृद्धिशब्देन ये आदेशः विधीयन्ते तेषां वृद्धि संज्ञा भवति वा, उत सामान्यरूपेण सर्वेषाम् आकार इकार औकाराणां वृद्धिसंज्ञा भवति वा इति विचार्य तत्र अतद्भावितपक्षः एव सिद्धान्तीकृतः। एवं तदनन्तर प्रस्तावे वृद्धिरादेचिति सूत्रं संज्ञासूत्रमिति कथं वयं जानीमः, तदर्थम् अथ संज्ञा इति संज्ञाधिकारः कर्तव्यः इत्याशङ्क्य तत्र बहून् विचारान् कृत्वा तत्र संज्ञासंज्ञसन्देहश्च एवम् इतरथा ह्यसम्प्रत्ययो यथा लोके इति एतान् अंशान् तत्र प्रस्तूय अन्ते तावत् आचार्याचारात् संज्ञासिद्धिः व्यवहारादेव लोके शास्त्रेऽपि च व्यवहारादेव संज्ञा सिद्ध्यति। अतः अस्य अथ संज्ञा इति पुनः प्रत्येकरूपेण कथनम् अनावश्यकं। तथा क्रियते चेत् अष्टमे अध्याये तस्य परमाम्रेडितमिति सूत्रपर्यन्तमपि अथ संज्ञा सूत्रस्य अधिकारः वक्तव्यः स्यात्, तदानीं महान् क्लेशः भवति। अतः अथ संज्ञा इति कल्पनम् अनावश्यकं भवति। तत्र आचार्यव्यवहारादेव एतत् सूत्रं संज्ञासूत्रमिति ज्ञातुं शक्यते इत्यावन् रूपेण निर्णयः कृतः। इतः इदानीम् उच्यते अत्र अन्योन्याश्रयदोषः सम्भवति। वृद्धिरादेचिति सूत्रेण आकारस्य ऐच् प्रत्याहारस्य च वृद्धिसंज्ञा भवति इत्यर्थः उच्यते, किन्तु अत्र अन्योन्याश्रयदोषः सम्भवति इत्यभिप्रायेण वार्तिकमिदम् आरभ्यते। सतो वृद्ध्यादिषु संज्ञाभावात् तदाश्रयेतरेतराश्रयत्वादप्रसिद्धिः इति। अस्य अर्थः सतः निष्पन्नस्य संज्ञाभावात् संज्ञायाः सम्बन्धात् तदाश्रये संज्ञाश्रये नाम संज्ञविधायके मृजेर्वृद्धिरित्यादौ शास्त्रे वृद्ध्यादिषु वृद्ध्यादिपदेषु इतरेतराश्रयत्वात् अन्योन्याश्रयत्वात् अप्रसिद्धिः वाक्यार्थ अप्रसिद्धिः। निष्पन्नानाम् आदैचां वृद्धिसंज्ञा क्रियते। मृजेर्वृद्धिः इत्यादि शास्त्रं वृद्ध्यादि संज्ञापदेनैव आदैचां विधानं करोति।
एतादृशस्थले संज्ञा उभावपि परस्पराश्रयो भवतः इति वाक्यार्थः न सिद्ध्यति। इतरेतराश्रयाणि च कार्याणि न प्रकल्पन्ते। तद्यथा लौकिकव्यवहारे नौः नाविबद्धा नेतरत्राणाय भवति। एकया नावा द्वितीया नौः बध्यते चेत् द्वयोरपि परस्पर त्राणाय संभवः न भवति। अतः परस्परम् इतरेतराश्रयाणि कार्याणि न प्रकल्पन्ते इति लौकिकव्यवहारं पुरस्कृत्य अत्रापि मृजेर्वृद्धिः इति शास्त्रं वृद्ध्यादिसंज्ञापदेन आदेचां विधानं करोति। अतः प्रथमतः वर्णान् विधाय अनन्तरं वृद्धिसंज्ञा वा अथवा वृद्धिसंज्ञया वर्णाः विधीयन्ते वा इति शङ्का जायते। इदानीं पुनः एकेन लौकिकव्यवहारेण इतरेतराश्रयाणि च कार्याणि न प्रकल्पन्ते इति कथितं, किन्तु एतादृशः अन्यत् अपि एकम् उदाहरणं दृश्यते। इदानीं शङ्का जायते, इतरेतराश्रयाण्यपि कार्याणि दृश्यन्ते। तद्यथा नौः शकटं वहति, शकटं च नावं वहति। अत्र वहनक्रियायाम् इतरेतराश्रयत्वाभावेपि अभिमतदेशान्तरप्राप्तिरूपे फले इतरेतराश्रयत्वमेव कार्यप्रयोजकं भवति। अतः इतरेतराश्रयाण्यपि कार्याणि दृश्यन्ते खलु इति चेत् तथा नास्ति। तत्र अन्यदेव जलं स्थलं वा कार्यसाधकं भवति। यतः यदा मार्गरूपेण गम्यते, शकटं गम्यते, तदानीं शकटं तावत् नावं वहति। यदा जलमार्गेण गम्यते तदानीं जले शकटस्य गमनस्य निषिद्धत्वात् तत्र नौः शकटं वहति। अतः जले नौः शकटं वहति, स्थले शकटं नावं वहति। किन्तु अत्र तथा नास्ति। अतः इतरेतराश्रयाणि कार्याणि विद्यपि सिद्ध्यन्त्येव, किन्तु तत्र अन्यत् किमपि कार्यसाधकं भवति, तथा अत्र नास्ति। अतः अत्र इतरेतराश्रयता वर्तते एव इति पुनः समाधानं दत्तं। पुनः शङ्कते, इतरेतराश्रयाः त्रयः वेणवः यथा कार्यसाधकाः न भवन्ति, एवमेव संज्ञासंज्ञिनौ इतरेतराश्रयौ वाक्यबोधं न जनयतः इति अन्यत् लौकिकम् उदाहरणं दत्तं। तत्र वस्तूनां भारमापनाय त्रीन् वेणून् एकत्र क्रमरूपेण संस्थाप्य यथा भारस्य मापनं क्रियते, तत्र ते यद्यपि त्रयः वेणवः कार्यसाधकाः न भवन्ति, एवमेव संज्ञासंज्ञिनौ इतरेतराश्रयौ वाक्यबोधं न जनयतः इति चेत् तथा नास्ति। तत्रापि लौकिकव्यवहारे त्रयः अपि वेणवः सूत्रादिना केलकादिना वा बद्धाः परस्पराश्रयाः भवन्तीति तत्र कार्यसाधकाः एव। तथा न संज्ञासंज्ञिनौ इति अत्र इतरेतराश्रयत्वं वर्तते एव। एवञ्च सताम् आदैचां संज्ञया भवितव्यं, संज्ञया च आदैचः भाव्यन्ते इति इतरेतराश्रयत्वात् कार्याणि न प्रकल्पन्ते इति चेत् सिद्धान्तः उच्यते सिद्धं तु नित्यशब्दत्वात् इति। नित्याः शब्दाः नित्येषु शब्देषु सताम् आदैचां संज्ञा क्रियते, न च संज्ञया आदैचः भाव्यन्ते। अतः व्याकरणशास्त्रे शब्दाः नित्याः भवन्ति। यदि प्रवाहनित्यत्वं वा भवतु अथवा नित्यत्वं वा भवतु, नित्यत्वं तु शब्दानां वैयाकरणैः अङ्गीक्रियते एव। अतः नित्याः शब्दाः नित्येषु शब्देषु सताम् आदैचां विद्यमानानाम् आदैचामेव इदानीं संज्ञा क्रियते, न च संज्ञया आदैचः भाव्यन्ते विधीयन्ते। यथा मृजेर्वृद्धिरित्यादौ न हि मृजेः अपूर्वः आकारः भाव्यते, किन्तु मृजौ उपदिष्टे मार्ष्टी इत्यादीनाम् असाधुत्वबुद्धिः प्राप्नोति इति तेषां साधुत्वान्वाख्यानं क्रियते। मृजेर्वृद्धिः इति सूत्रेण मृजुधातोः वृद्धिः विधीयते प्रत्यये परे। तत्र प्रत्यये परे मृजुधातुः मार्ष्टी इत्यादीनाम् असाधुत्वं, तद्भिन्नप्रत्यये परे तावत् असाधुत्वम्, एवञ्च
लौकिकव्यवहारे ये शब्दाः वर्तन्ते तेषां साधुत्वसम्पादनार्थमेव शास्त्रं प्रयुज्यते, न तु अपूर्वरूपेण तेषां साधुत्वसम्पादनार्थम्। अतः शब्दाः लोके नित्या एव वर्तन्ते, नित्यानां शब्दानां साधुत्वसम्पादनार्थमेव शास्त्रम् उपयुज्यते। पुनः अयं प्रश्नः जायते, यदि नित्याः शब्दाः किमर्थं शास्त्रम् इति। अनेन अभिप्रायेणैव वार्तिकाचार्यः वार्तिकं विदधाति, किमर्थं शास्त्रमिति चेत् निवर्तकत्वात् सिद्धम् इति समाधानम् उक्तं। तस्य अर्थः मृजूशुद्धो इति धातुः धातुपाठे ऋदुपधः पठ्यते। तत्र केषुचित् प्रत्ययेषु मार्ष्टि इत्यादि वृद्धिघटितरूपाणि, केषुचित् प्रत्ययेषु मृष्टः मृष्टवान् इत्यादि रूपाणि च श्रूयन्ते। तत्र मृष्टः मृष्टवान् इत्यादिषु तक्तवतु निष्ठा इति तक्तवतु द्वौ प्रत्ययौ निष्ठा इति सूत्रेण विहितौ। तत्र तक्तवतु प्रत्ययोः ककारः इत्संज्ञारूपेण वर्तते इति। तत्र वृद्धौ प्राप्तायां किङिति च इति सूत्रेण निषेधः विधीयते। एवञ्च मृजेर्वृद्धिः इति सूत्रेण वृद्धिः विधीयते, किङिति च इति सूत्रेण निषेधोऽपि विधीयते। तत्र सन्देहः जायते, कुत्र वृद्धिः कर्तव्या कुत्र वृद्धिः न भवति इति। तत्र मृजेर्वृद्धिः इति सूत्रेण अकिङित्सु प्रत्ययेषु मृजि प्रसंगे मार्जिः साधुर्भवति, अन्यत्र तु मृज् इत्येवं बोधयितुं शास्त्रस्य आवश्यकता वर्तते। एवञ्च लौकिकव्यवहारान् दृष्ट्वा यत्र वृद्धेः प्राप्तिः वर्तते, लौकिकव्यवहारे वृद्धिघटितरूपाणि वर्तन्ते, तत्र मृजेर्वृद्धिः सूत्रेण अवश्यं वृद्धिः कर्तव्या इति। यत्र तु तथा वृद्धिः न दृश्यते, किङित्सु प्रत्ययेषु वृद्धिः न दृश्यते, तत्र वृद्धिम् अकृत्वा एव रूपाणि प्रयोक्तव्यानि इति। यावन् रूपेण अत्र शब्दानां नित्यत्वात् ये शब्दाः लोके व्यवह्रियन्ते तेषां साधुत्वसम्पादनार्थमेव एतत् शास्त्रमुपयुज्यते। अतः मृजिप्रसंगे मार्जिः साधुर्भवति केषुचित् तावत् मृजित्येव साधुर्भवति इति बोधयितुमेव अत्र। एवञ्च अत्र अन्योन्याश्रय दोषः नास्ति इति अयं प्रथमः अंशः अत्र भाष्यकारेण सम्यक् निरूपितः वर्तते। इदानीं द्वितीयः अंशः भवति, प्रत्याहारे ये ये वर्णाः वर्तन्ते सा संज्ञा अजादि संज्ञाः किं समुदायस्य भवन्ति उत एकैकस्य वर्णस्य भवन्ति इति। तत्र वृद्धिरादैच् सूत्रेण आदैच् वर्णानां वृद्धिसंज्ञा विधीयते। तत्र किमियं संज्ञा प्रत्येकं एकैकस्य वर्णस्य भवति वा उत समुदायस्य वा इति सन्देहः। यद्यपि एतादृशसन्देहः अजादिप्रत्याहारेष्वपि अस्माकम् आगच्छति, किन्तु एतत् प्रथमं सूत्रं भवति इति हेतोः प्रथमतः अत्र इयं शङ्का जायते। इदानीम् आदैच् इति संज्ञा एकैकस्य वर्णस्य भवति वा अथवा समुदायरूपेण आकार ऐकार औकाराणां त्रयाणां मिलित्वा भवति वा इति। तत्रेदं वार्तिकं प्रथमम् आरभ्यते वृद्धिगुणसंज्ञयोः प्रत्येकं वचनम् इति। गुणसंज्ञा वृद्धिसंज्ञा च प्रत्येकं भवतः इति वक्तव्यम्। तेन समुदायस्य संज्ञा वार्यते, अन्यथा मृजेर्वृद्धिः इत्यादौ समुदायः आदेशः प्राप्नोति। यतः संज्ञाः तावत् पाणिन्याचार्यस्य शैलीम् अनुसृत्य काश्चन संज्ञाः समुदायस्य क्रियन्ते। यथा हलोऽनन्तरः संयोगः इति सूत्रेण द्वयोः हलोः मध्ये यत्र अजा व्यवधानं न भवति तत्र त्रयाणां वा द्वयोर्वा मिलित्वा एव तत्र संयोगसंज्ञा विधीयते। काश्चन संज्ञाः सामान्यरूपेण यथा परसन्निकर्षः संहिता, तत्र संहिता संज्ञा कस्या इति स्पष्टरूपेण नास्ति, किन्तु वर्णानाम् अतिशयितः सन्निधिः या वर्तते तस्य संहिता इति संज्ञा विधीयते। एवं काश्चन संज्ञाः सामान्यरूपेण वर्णानां विधीयन्ते, काश्चन संज्ञाः प्रत्येकम् एकैकस्य वर्णस्य विधीयते। अतः इदानीम् अस्माकं सन्देहः जायते, तत्र यथा सामान्यरूपेण समुदायस्य संज्ञाः प्रवर्तन्ते वा अथवा एकैकस्य संज्ञा प्रवर्तते वा इति।
यम अदें गुणः इति सूत्रेण गुणसंज्ञा विधीयते। आ ये वो वर्णानां गुणसंज्ञा भवति इति सूत्रार्थः। अत्रापि सन्देहः जायते, किं मिलित्वा इयं संज्ञा प्रवर्तते उत एकैकस्य वा इति। तर्हि अत्र पूर्वपक्षः क्रियते एवम्, अन्यत्र सह वचनात् समुदाये संज्ञा प्रसंगः इति। यत्न साध्या समुदाय प्रतिपत्तिरिति यत्नाभावे न भवति। अतः पाणिन्याचार्यः अपि यत्र इच्छति सहभूतानां कार्यं करोति तत्र सहग्रहणम्। यदि समुदायस्य संज्ञा अपेक्षिता भवति तत्र प्रयत्नं विना समुदायस्य नैव सिद्ध्यति। अतः समुदायस्य संज्ञा अपेक्षिता भवति चेत् तत्र अवश्यं कश्चन प्रयत्नः कर्तव्यः इत्यभिप्रायेण पाणिन्याचार्यः अपि सह सुपा इति सूत्रे सहग्रहणं स्थापितवान्। एवम् उभे अभ्यस्तम् इति सूत्रेपि सह शब्दं योजयित्वा अत्र समुदायस्यैव संज्ञा भवति इत्युच्यते। एवम् अत्र गुणसंज्ञा सूत्रे वा अथवा वृद्धिसंज्ञा सूत्रे वा सहग्रहणं नास्ति, अतः समुदायप्रतिपत्तिः नास्ति खलु। एवञ्च एकैकस्यैव अत्र संज्ञा भवति। यदि समुदायस्य संज्ञा अपेक्षिता भवति तर्हि तत्र सहग्रहणम् अवश्यं कर्तव्यं भवति खलु इति सन्देहः जायते। वार्तिकेन पुनः एवम् आशंका क्रियते, प्रत्यवयवञ्च वाक्यपरिसमाप्तेः इति। प्रत्यवयवञ्च वाक्यपरिसमाप्तिः दृश्यते। तद्यथा देवदत्त यज्ञदत्त विष्णुमित्राः भोज्यन्ताम् इति प्रयुज्यते। तत्र भोजनक्रिया तावत् एकैकस्मिन् परिसमाप्यते, न चोच्यते प्रत्येकमिति। प्रत्येकञ्च भुजिः परिसमाप्यते। वार्तिके वाक्यशब्देन प्रत्यवयवञ्च वाक्यपरिसमाप्तिः इत्यत्र वाक्यशब्देन वाक्यार्थः फलमुच्यते। तच्च फलम् अस्मिन् प्रयोगे देवदत्तादीनां भोजनमेव। तस्य च एतदेव रूपं यत् प्रत्येकपरिसमाप्त्या सम्पद्यते अन्नादिरूपत्वात् तृप्तिफलत्वाच्च भोजनस्य। भोजनादिकं क्रियते चेत् तत्र किं फलं भवति? तृप्तिरेव फलं भवति। एवञ्च सा तृप्तिः यदि एकस्यैव जायते तर्हि सर्वे तृप्ताः न भवन्ति। अतः अन्नादनादिरूपत्वात् तृप्तिफलत्वाच्च भोजनस्य अत्र भोजनक्रिया तावत् भुजिक्रिया तावत् प्रत्येकं परिसमाप्यते न समुदाये। एवं नाट्यक्रिया तु समुदाये समाप्यते। गीतादिक्रिया समुदायत्वात् तस्याः। संयोगसंज्ञा तु अनर्थत्वात् समुदाये प्रवर्तते। तत्र संयुज्यन्ते वर्णाः इति अस्मिन्नित्यनेन संयोगसंज्ञा तत्र अन्वर्थबलात् विग्रहवाक्यबलात् समुदाये प्रवर्तते। वृद्धिसंज्ञा तु लक्ष्ये पृथगादैचां दर्शनात् मालादीनाञ्च इति लिङ्गाच्च प्रत्येकं व्यवतिष्ठते। नाम अत्र वृद्धिः भवति इत्युच्यते चेत् तत्र एकस्य वर्णस्य आ ऐ औ इति वर्णत्रयसमुदायः वृद्धिरूपेण कर्तुं न शक्यते। अतः तत्तत् प्रयोगान् अनुसृत्य वृद्धिसंज्ञा एकैकस्य वर्णस्य भवति। काश्चन संज्ञाः तावत् समुदायस्य प्रवर्तन्ते। पुनः इयं शङ्का जायते, समुदाये वाक्यपरिसमाप्तिः इत्यपि दृष्टान्तः विद्यते। पूर्वं तावत् प्रत्यवयवञ्च वाक्यपरिसमाप्तेः इति दृष्टान्तं पुरस्कृत्य यथा भोजनक्रिया प्रत्येकं परिसमाप्यते एवम् इयं वृद्धिसंज्ञा अपि एकैकस्य वर्णस्य भवति इत्युक्तमस्ति। किन्तु तद्विरुद्धरूपेण अन्यः अपि एकः दृष्टान्तः लोके दृश्यते। तद्यथा समुदाये वाक्यपरिसमाप्तिः इत्यपि दृष्टान्तः वर्तते। लोके गर्गाः शतं दण्ड्यन्ताम् अर्थिनश्च राजानो हिरण्येन भवन्ति न च प्रत्येकं दण्डयन्ति इति श्रूयते। ये राजानः वर्तन्ते ते 100 रूप्यकं दण्डरूपेण यत्र विधानं कुर्वन्ति तत्र राज्ञः तावत् 100 रूप्यकमेव आवश्यकं भवति। 100 रूप्यकम् एकेन दीयते वा समुदायरूपेण दीयते वा समुदाये कैश्चित् दीयते वा इति तु राज्ञः अनावश्यकः विषयः भवति।
एवञ्च गर्गाः शतं दण्ड्यन्ताम् इत्यत्र गर्गेभ्यः शतरूप्यकं दण्डरूपेण स्वीकरणीयम् इत्युच्यते चेत् अर्थिनश्च राजानः हिरण्येन भवन्ति। राज्ञः हिरण्यदानमेव आवश्यकं भवति, न च प्रत्येकं दण्डयन्ति। किन्तु दण्डनक्रियायां तावत् प्रत्येकम् एकैकस्य भवति, किन्तु दानसमये तावत् शतरूप्यकसमर्पणविषये तावत् एकैकेन दीयते वा समुदायरूपेण दीयते वा इति राज्ञः अनावश्यकः विषयः। एवञ्च अनेन न्यायेन समुदायेऽपि वाक्यपरिसमाप्तिः दृश्यते। कथञ्च समन्वयः? एवञ्च एकेन न्यायेन एकैकस्य संज्ञा भवति इत्युच्यते, अन्येन न्यायेन समुदाये वाक्यपरिसमाप्तिः इति न्यायेन समुदाये वाक्यार्थः उच्यते। एवञ्च इदानीं भिन्नरूपेण अत्र दृष्टान्तः दृश्यन्ते, अतः अत्र कथं समन्वयः भवति इति चेत् उच्यते लोके तावत् प्रकरणमनुसृत्य दृष्टान्तद्वयमपि स्वीक्रियते। शास्त्रेऽपि यत्र समुदायस्य संज्ञा वक्तव्या भवति तत्र सहग्रहणं विनापि अन्वर्थत्वबलात् महासंज्ञाकरणसामर्थ्याद्वा तत्र समुदायः गृह्यते। यथा समासः, संयोगः इत्यादि संज्ञादयः। तत्र संयोगसंज्ञा तावत् हलोऽनन्तरा संयोगः इति सूत्रेण विधीयते। एवं समासः अपि समसनं संक्षेपेण कथनं पदार्थयोः संक्षेपेण कथनमेव समासः इत्युच्यते। एवञ्च तत्र संयोग समासादि संज्ञाः समुदायस्य प्रवर्तन्ते, किन्तु एवं प्रत्येकमिति पदाभावेपि कार्यसिद्ध्यर्थम् अजादि संज्ञाः प्रत्येकमेव अन्वयं प्राप्नुवन्ति। तत्र कारणं किं भवति इति चेत् इदानीं सिचुवृद्धिः परस्मैपदेषु इति सूत्रेण वा मृजेर्वृद्धिः अथवा अचोयणिति इत्यादि सूत्रैः यत्र यत्र वृद्धिर्वा अथवा सार्वधातुकार्धातुकयोः इत्यादि सूत्रैः यत्र गुणो वा विधीयते तत्र एकस्य वर्णस्य स्थाने त्रयाणां वर्णानां समुदायरूपेण विधानम् असम्भवमिति हेतोः अत्र तावत् एकैकस्य वर्णस्य संज्ञाः प्रवर्तन्ते। एवञ्च वृद्धिसंज्ञा तावत् प्रत्येकम् आकारस्य ऐकारस्य औकारस्य भवति। एवमेव गुणादिसंज्ञाः अपि तत्तत् प्रकरणमनुसृत्य प्रत्येकमेव प्रवर्तन्ते। एवञ्च फलितरूपेण अयं सारांशः भवति, काश्चन संज्ञाः प्रत्येकम् एकैकस्य वर्णस्य भवन्ति, काश्चन संज्ञाः समुदायस्य भवन्ति। तत्र समुदायस्य यत्र संज्ञाः विधीयन्ते तत्र तावत् अन्वर्थत्वबलात् अथवा महासंज्ञाकरणसामर्थ्याद्वा समुदाये सा संज्ञा प्रवर्तते। अन्यत्र तावत् अजादिसंज्ञाः हलादिसंज्ञाश्च तत्र एकैकस्य वर्णस्य भोजनदृष्टान्तन्यायं पुरस्कृत्य प्रवर्तते इति अस्मिन् व्याकरणशास्त्रे उभयथापि प्रवृत्तिः दृश्यते। एवञ्च तत्र प्रकरणमनुसृत्य प्रत्येकं वा समुदायस्य वा संज्ञा यथा प्रवर्तते तथा अस्माभिः निर्णयः कर्तव्यः अस्ति। अयं द्वितीयः अंशः, एकैकस्य संज्ञा वा वृद्ध्यादिसंज्ञाः एकैकस्य प्रवर्तन्ते वा उत समुदायस्य वा इति निर्णयः भाष्यकारेण अत्र स्पष्टं प्रतिपादितं वर्तते, निर्णयः प्रतिपादितः वर्तते। तृतीयः अंशः भवति वृद्धिरादैच् इत्यत्र तप्रकरणं क्रियते। अस्य तप्रकरणस्य किं प्रयोजनं वर्तते इति। यतः वृद्धिरादैच् इति सूत्रे आत् इति तप्रकरणस्य किं प्रयोजनमिति शङ्का जायते। अथ किमर्थमाकारस्तपरः क्रियते इति भाष्यम्। प्रश्नकर्तुः अयमाशयः, जातिपक्षे एकेन उच्चरितेन वर्णेन अकारादिना तत् जात्याश्रय सकलव्यक्तीनां ग्रहणे प्राप्ते भिन्नकालनिवृत्त्यर्थं तप्रकरणम् अथवा व्यक्तिपक्षे आकारस्य अनन्तत्वेन सवर्णग्रहणे अप्राप्ते गुणान्तरयुक्तानां ग्रहणार्थं वा तप्रकरणम् इति। एवञ्च अस्मिन् व्याकरणशास्त्रे त्रयः पक्षाः वर्तन्ते। एकः व्यक्तिपक्षः, तत्र व्यक्तिपक्षे गुणभेदकत्वपक्षः। द्वितीयः व्यक्तिपक्षे गुणाभेदकत्वपक्षः। तृतीयः जातिपक्षः। एते त्रयः पक्षाः अपि अत्र व्याकरणशास्त्रे अङ्गीक्रियन्ते। इदानीं
तपरस्तत्कालस्य इति सूत्रेण सवर्ण सर्वेषां सवर्णानां ग्रहणे प्राप्ते नियमः क्रियते वा उत विधानं क्रियते वा इति सन्देहो जायते। तत्र यदि व्यक्तिपक्षः गुणभेदकत्वपक्षः स्वीक्रियते तर्हि यस्याः व्यक्तेः उच्चारणं तस्याः व्यक्तेः एकस्या एव ग्रहणं भवति। इतरेषां सवर्णानां ग्रहणं न प्राप्नोति व्यक्तिपक्षे गुणभेदकत्वपक्षे। इतरेषां सवर्णानां ग्रहणार्थं तपरकरणम् आवश्यकं भवति इति अयम् एकः सिद्धान्तः। द्वितीयः पक्षः भवति व्यक्तिपक्षे गुणाभेदकत्वपक्षः। गुणाः अभेदकाः इति पक्षः स्वीक्रियते चेत् एकेन अकारेण अष्टादशानां ग्रहणं प्राप्नोत्येव। तर्हि अनेन तकारेण किं क्रियते चेत् सवर्णनियमः क्रियते। सर्वेषां सवर्णानां ग्रहणं नास्ति, तत्र षण्णामेव सवर्णानां ग्रहणं कर्तव्यम् इति नियमः क्रियते। तृतीयः पक्षः भवति जातिपक्षः। जातिपक्षः तावत् सर्वैः प्रायशः अङ्गीक्रियते। यथा एकया गोव्यक्त्या सर्वासां गवां ग्रहणं भवति, एकेन घटेन सर्वेषां भिन्न भिन्न आकारोपेतानां गुणोपेतानां च सर्वेषां घटानां ग्रहणं भवति। एवमेव एकेन अकारेण उच्चरितेन अकारे विद्यमानानां सर्वेषाम् अष्टादशानामपि भेदानां ग्रहणं भवति इति त्रयः पक्षाः व्याकरणशास्त्रे अङ्गीक्रियन्ते। इदानीम् अत्र आत् ऐचिति आदैचिति उच्यते। आच्च ऐच्च आदैचिति। एवञ्च आत् इत्यत्र अयं तकारः किं कस्मिन् पक्षे उपयुज्यते? तत्र व्यक्तिपक्षे गुणभेदकत्वपक्षे वा गुणाभेदकत्वपक्षे वा जातिपक्षे वा इति सन्देहो जायते। तदा एवं समाधानम् उच्यते आकारस्य तपरकरणं सवर्णार्थम् इति। व्यक्तिः पदार्थः भेदकाश्च गुणाः इति पक्षे यद्गुणस्यैव उच्चारणं तद्गुणस्यैव संज्ञा प्रसंगे गुणान्तरयुक्तानामपि उदात्तानुदात्तस्वरितानां संज्ञा प्रतिपत्त्यर्थं तपरत्वं क्रियते। व्यक्तिः पदार्थः भेदकाश्च गुणाः इति अयं प्रथमः पक्षः। अस्मिन् पक्षे येन गुणेन यस्य वर्णस्य उच्चारणं भवति तस्य एकस्यैव ग्रहणं भवति, तद्गुणान्तरयुक्तानाम् अन्येषां तु ग्रहणं न भवति। यतः अकारे अष्टादश भेदाः वर्तन्ते। एकैकस्मात् वर्णात् द्वितीयः वर्णः नितरां भिन्नः एव भवति। हर्स्व उदात्त अनुनासिकः, हर्स्व उदात्त अननुनासिकः, हर्स्व अनुदात्त अनुनासिकः, हर्स्व अनुदात्त अननुनासिकः, हर्स्वस्वरित अनुनासिकः, हर्स्वस्वरित अननुनासिकः। एवं दीर्घे प्लुते च एकैकस्मिन् हर्स्वे षट् भेदाः, दीर्घे षट् भेदाः, प्लुते च षट् भेदाः वर्तन्ते। अतः एकैकस्मात् वर्णात् द्वितीयः वर्णः नितरां भिन्नः एव भवति। स्वल्पः गुणभेदः तत्र दृश्यते एव। इदानीं व्यक्तिपक्षे गुणाः भेदकाः इति पक्षे येन गुणेन यस्य वर्णस्य उच्चारणं जातं तादृशः अन्यः तत्र वर्णः नास्ति। एवञ्च इदानीं हर्स्वे एकेन गुणेन एकस्य वर्णस्य उच्चारणं भवति चेत् इतोपि तत्र हर्स्वे पञ्चभेदाः अवशिष्टाः, तेषां तु ग्रहणं न प्राप्नोति। एवं दीर्घे एवं प्लुतेपि तत्र इतरेषां सवर्णानां ग्रहणे अप्राप्ते इतरेषां सवर्णानां ग्रहणसिद्ध्यर्थं तपरकरणम् आवश्यकं भवति। प्रकृते आत् इत्यत्र यः दीर्घः वर्तते, दीर्घेपि षड्भेदाः सन्ति। अयं दीर्घ आकारः कस्मिंश्चित् गुणे एकेन गुणेन उच्चरितः स्यात् तर्हि अवशिष्टानां दीर्घे विद्यमानानां पञ्चानां सवर्णानां ग्रहणे अप्राप्ते तत्र तेषां ग्रहणसिद्ध्यर्थं तपरकरणम् आवश्यकं भवति इति। तत्र यद्गुणस्य भेदकाश्च गुणाः इति पक्षे यद्गुणस्यैव उच्चारणं तद्गुणस्यैव संज्ञा प्रसंगे गुणान्तरयुक्तानामपि उदात्त अनुदात्त स्वरितानां संज्ञा प्रतिपत्त्यर्थम् अत्र तपरत्वं क्रियते। तत्र पुनः शंका जायेत,
गुणान्तरयुक्तानां ग्रहणं कथं न भवति? यतः अभेदकाः गुणाः इति भाष्यकारः वदति। मुण्डेन हि कृते चौर्ये कुन्तलित्वावस्थायामपि चौरोऽयमिति व्यपदिश्यते एव इति। कश्चन मुण्डरूपेण स्थित्वा चौर्यं कृतवान्, किन्तु किञ्चित् कालानन्तरं स एव कुन्तलित्वावस्थायां कुन्तलान् धृत्वा चरति। किन्तु इतः पूर्वं मुण्डेन यत् चौर्यं कृतं वर्तते तत् कार्यस्य फलितम् इदानीं कुन्तलित्वावस्थायामपि अनेन प्राप्तव्यमेव भवति। किन्तु सा व्यक्तिः भिन्ना, इयं व्यक्तिः भिन्ना इति वक्तुं न शक्यते, यतः गुणाः अभेदकाः भवन्ति इति कृत्वा अयं चौरः इत्येव व्यपदिश्यते एव। एवमेव एकेन स्वरेण उच्चारितः अन्यस्य ग्रहणं करोत्येव खलु इति चेत् तथा नास्ति। लोके तावत् व्यवहारः यद्यपि द्विधा वर्तते, एकः व्यवहारः वर्तते भेदकत्वात् स्वरस्य इति। एवञ्च भेदकाः उदात्तादयः भवन्ति। तत्र वेदाध्ययनसमये अध्यापकः उदात्त अनुदात्त स्वरितरूपेण वेदम् उच्चारयति। तं श्रुत्वा छात्रः अपि तत्र यथा उदात्तादीनाम् उच्चारणं भवति तथैव उच्चारणं तेन अवश्यं कर्तव्यमस्ति। किन्तु यदि उदात्ते कर्तव्ये कदाचित् छात्रः अनुदात्तं करोति चेत् उपाध्यायः स्पष्टरूपेण बोधयति, भवान् तत्र उदात्ते कर्तव्ये अनुदात्तस्वरं करोति। अत्र अयं गुणः अयं स्वरः भिन्नः भवता प्रवर्त्यते। अतः उपाध्यायः उदात्तादिना वक्तव्ये अन्यथा वदते छात्राय एकवारं द्विवारं उक्त्वा तृतीयवारं कुपितः सन् चपेटिकां ददाति इति एकम् उदाहरणं तत्र भाष्यकारेण प्रदर्शितं वर्तते। तत्र खण्डिकोपाध्यायः शिष्याय चपेटां ददाति, अन्यत्वं करोषीति इत्यावन् रूपेण भाष्यकारेण उदाहरणं दत्तमस्ति। नाम यः अध्यापकः वर्तते सः द्विवारं त्रिवारं बोधयित्वा तथापि सः छात्रः अन्यं स्वरं करोति चेत् तत्र कुपितः सन् अयं गुणः अयं स्वरः भवता भिन्नरूपेण प्रवर्त्यते। अत्र तु उदात्तस्वरः कर्तव्यः, भवता तु अनुदात्तस्वरः क्रियते इत्यावन् रूपेण स्वरभेदं प्रदर्श्यैव तत्र अध्यापनं करोति। एवञ्च यत्तत्र तेन ज्ञायते स्वराः भेदकाः इति। एवमेव अन्यद्वार्तिकमपि उच्यते भेदकत्वात् गुणस्य इति। आनुनासिक्यं नाम गुणः तद्भिन्नस्यापि यथा ग्रहणं स्यात् इत्येतदर्थमेवं वार्तिकम् आरब्धम्। कथं पुनः ज्ञायते गुणाः भेदकाः इति चेत् एवं हि दृश्यते लोके एकमेव द्रव्यम् उदकं नाम तस्य गुणभेदात् अन्यत्वं भवति, अन्यदिदं शीतम् अन्यदिदम् उष्णमिति। यद्यपि उदकं लोके एकमेव वर्तते तथापि शीतं जलमानय उष्णं जलमानय इति व्यवहारे तावत् शीतगुणम् उदके आरोप्य एतत् शीतगुणोपेतम् उदकम् एतत् उष्णगुणोपेतम् उदकम् इति व्यवहारः क्रियते। यद्यपि भेदः उदके नास्ति किन्तु उदके विद्यमानगुणे वर्तते, तथापि तं गुणं तस्मिन् उदके आरोप्य एतत् शीतं जलम् एतत् उष्णं जलम् इति लोके व्यवहारः क्रियते। अतः लोके गुणाः भेदकाः भवन्ति, एवं स्वराः अपि भेदकाः भवन्ति इति प्रकृते आत् इत्यत्र यत् तप्रकरणं वर्तते तत्र गुणाः भेदकाः इति पक्षे येन गुणेन यस्य उच्चारणं भवति अन्यस्य ग्रहणार्थं तत्र तप्रकरणम् आवश्यकमेव भवति। एवञ्च विध्यर्थम् एतत् तप्रकरणं भवति इति गुणाः भेदकाः इति पक्षे एतत् तपरस्तत्कालस्य सूत्रेण यत् तप्रकरणं क्रियते तत् तप्रकरणं तावत् गुणानाम् इतरेषां गुणानां ग्रहणार्थं विध्यर्थमेव भवति। किन्तु एवमेव लोके अन्यः अपि दृष्टान्तः श्रूयते। लोके
अभेदकाः अपि गुणाः दृश्यन्ते। तद्यथा देवदत्तः मुण्ड्यपि जट्यपि शिक्ष्यपि स्वमाख्यां न जहाति। एक एव बालकः देवदत्तः, सः कदाचित् मुण्डी भवति, कदाचित् सः जटी भवति, कदाचित् शिखी भवति। तथापि अवस्थाः भिन्नाः भिन्नाः भवन्ति चेदपि तस्य नाम तावत् सर्वदा देवदत्तः एव भवति। अतः गुणाः अभेदकाः भवन्ति इति। एवमेव तथा बालः, युवा, वृद्धः इति एताः तिस्रः अवस्थाः सर्वेषां मनुष्याणां वर्तन्ते एव। तथापि अवस्थायाः भेदे जातेपि व्यवहारः, नाम्नः व्यवहारः तावत् भिन्नः न भवति। बाल्यावस्थायामपि स एव चैत्रः बालः, युवावस्थायामपि स एव चैत्रः, वृद्धावस्थायामपि स एव चैत्रः। एवमेव देवदत्तः, अवस्थात्रयेपि देवदत्तः इत्येव व्यवह्रियते। एवमेव वत्सः, दम्यः, बलिवर्धः इति पशुषु अपि एतेपि व्यवहारः दृश्यन्ते। अत्रापि अवस्थाभेदे जातेपि स्वमाख्यां न जहाति। एवञ्च उभयमिदं गुणेषु उक्तं भेदकाः अभेदकाश्च इति चेत् अत्र आम्नाय शब्दाः नियतस्वराः इति वेदे गुणानां भेदकत्वं, लोके तु उभयथा व्यवहारः। यतः वैदिकाः शब्दाः स्वरप्रधानाः भवन्ति, आम्नाय शब्दाः नियतस्वराः। तत्र स्वरभेदः कदापि नैव कर्तव्यः भवति। येन गुणेन येन स्वरेण गुरुपरम्परया ये शब्दाः उच्चार्यन्ते ते शब्दाः तथैव नियतस्वररूपेण वक्तव्याः भवन्ति। तदानीमेव ते शब्दाः अदृष्टफलकाः भवन्ति। अतः लोके तावत् तथा नियमः नास्ति। लोके तु उभयथा व्यवहारः वर्तते, गुणाः भेदकाः गुणाः अभेदकाः। वेदे तावत् नीतस्वराः शब्दाः इति कृत्वा, आम्नाय शब्दाः इति कृत्वा तत्र सर्वदा गुणानां भेदकत्वमेव दृश्यते। तर्हि अत्र किं स्वीकरणीयं भवति? गुणाः भेदकाः इति वा गुणाः अभेदकाः इति वा, कः पक्षः अत्र स्वीकरणीयः सिद्धान्तरूपेण इति चेत् पाणिन्याचार्यः वदति अत्र अभेदका एव गुणाः इति पक्षः स्वीकरणीयः इति। तत्र अभेदकाः एव गुणाः इति पक्षः स्वीकरणीयः इत्यत्र किं प्रमाणम् उच्यते पाणिन्याचार्येण इति चेत् पाणिन्याचार्यः निर्दिशति अस्थिदधिसक्त्यक्षणामनमुदात्तः इति सूत्रं निर्दिशति। अनेन सूत्रेण एते अस्थि दधि सक्थि अक्षि एतेषां शब्दानाम् अनङ्गादेशः विधीयते। यद्यपि सूत्रेण अनङ्गुदात्तः इति अयम् अनङ्गादेशः उदात्तस्वरसहितोऽपि भवति इत्युच्यते। किमर्थम् उदात्तस्वरसहितः इति कथनं? तत्र उदात्तस्वरेणैव उच्चार्यते चेत् अस्माभिः ज्ञायते अयम् अनङ्गादेशः उदात्तस्वरेण प्रयोक्तव्यः इति। एवञ्च स्वरेणैव उच्चारणीये पुनः अयम् अनङ्गादेशः उदात्तस्वरयुक्तो भवति इति कथनेन ज्ञायते अभेदकाः गुणाः इति। यतः उदात्तस्वरेणैव उच्चारणीये अनङि पुनः उदात्तग्रहणं व्यर्थीभूय ज्ञापयति गुणाः अभेदकाः इति। तस्मात् गुणरहितस्य उच्चारणाभावात् नान्तरीयकत्वात् उच्चार्यमाणोऽपि गुणः प्रयत्नमन्तरेण न विवक्षितः इति ज्ञायते। अस्माभिः ये शब्दाः उच्चार्यन्ते ते शब्दाः यस्मिन् कस्मिन् गुणे नाम येन केनापि स्वरेणैव उच्चार्यन्ते। अतः अत्र प्रयत्नवशात् अस्माभिः उच्चारणं तथा न क्रियते, व्यवहारवशात् अस्माभिः उच्चार्यन्ते शब्दाः। किन्तु यत्र तु अयम् उदात्तरूपेण वक्तव्यः अथवा अयम् अनुदात्तः भविष्यति यावन् रूपेण पाणिन्याचार्यः तत्र स्वरयुक्तं विदधानं करोति तत्र तावत् अवश्यं तेन स्वरेणैव ते आदेशाः कर्तव्याः भवन्ति। अतः गुणरहितस्य उच्चारण अभावात् नान्तरीयकत्वात् उच्चार्यमाणोऽपि गुणः प्रयत्नमन्त्रेण न विवक्षितः इति ज्ञायते। इदानीम् अयं प्रश्नः जायते, तर्हि अभेदकाः गुणाः
यदि तर्हि अभेदकाः गुणाः अनुदात्तादेः अन्तोदात्ताच्च यदुच्यते तत् स्वरितादेः स्वरितान्ताच्च प्राप्नोति इति चेत् तथा नास्ति। आश्रीयमाणः गुणः भेदको भवति। तद्यथा शुक्लमालभेत कृष्णमालभेत इति। तत्र यः शुक्लः आलब्धव्ये कृष्णमालभते न हि तेन यथोक्तं कृतं भवति। एवञ्च अभेदकाः गुणाः इति पक्षे आकारेण सवर्णानां सर्वेषां ग्रहणं सिद्ध्यति इति तदर्थं तपरकरणम् अनावश्यकमेवेति निश्चिते पुनः पूर्वपक्षे एवं शङ्कते असन्देहार्थस्तर्हि तकारः ऐजित्युच्यमाने सन्देहः स्यात् किमिमौ ऐचावेव आहोस्वित आकारोप्यत्र निर्दिश्यते इति। यदि तकारं विना आ ऐ इति आ ऐच् अनयोः यदि सन्धिः क्रियते तर्हि वृद्धिरैच् इत्येव सूत्रं भविष्यति। तर्हि ऐज् इत्यत्र किम् अत्र आकारः वर्तते वा अथवा केवलम् ऐच् प्रत्याहारः एव वा इति सन्देहो जायते। अतः स्पष्टप्रतिपत्त्यर्थम् अत्र तप्रकरणम् आवश्यकं भवति। आत् ऐच् इत्युच्यते चेत् अयम् आकारः तथा ऐच् एतेषां वृद्धिसंज्ञा भवति इति सन्देहरहितरूपेण निश्चयरूपेण वृद्धिसंज्ञा अस्माभिः ज्ञातुं शक्यते खलु इति चेत् तथा नास्ति। सर्वसन्देहेषु च इदमुपतिष्ठते व्याख्यानतो विशेषप्रतिपत्तिः न हि सन्देहादलक्षणम् इति। त्रयाणाम् आकार ऐकार औकाराणां ग्रहणमिति व्याख्यास्यामः। अन्यत्रापि एवं जातीयकेषु सन्देहेषु न कञ्चित् यत्नं करोति। तद्यथा औतोंशसोः इति सूत्रेण आ ओतः अंशसोः औतोंशसोः इत्यत्र अत्र आ यथा अमिषसि च इति तत्र व्याख्यानं क्रियते तत्र एवमेव आ ऐच् इत्यत्रापि व्याख्यास्यते। तर्हि मुख्यं प्रयोजनं किमिति सन्देहे सिद्धान्तिना उच्यते तप्रकरणस्य एतत् प्रयोजनं यत् आन्तर्यतः त्रिमात्र चतुर्मात्राणां स्थानिनां त्रिमात्र चतुर्मात्राः आदेशाः मा भूवन्निति। यथा खट् वा इन्द्रः खट् वेन्द्रः खट् वा उपगवः खट् उपगवः इत्यादि। तत्र खट्वा इन्द्रः इत्यत्र खट्वा इति आकारः द्विमात्रिकः इन्द्रः इकारः एकमात्रिकः। तयोः त्रय आकार इकारयोः स्थाने यः गुणः कर्तव्यः सः स्थानिसाम्यं पुरस्कृत्य त्रिमात्रिकः आदेशः कर्तव्यः स्यात्। तपकरणे कृते तावत् तपरस्तत्कालस्य इति नियमात् त्रिमात्र चतुर्मात्राणां स्थानिनां त्रिमात्र चतुर्मात्राः आदेशाः न भवन्ति। किन्तु तपरस्तत्कालस्य इति सूत्रे तः परो यस्मात् सः तपरः तात्परः तपरः इति बहुव्रीहिः तत्पुरुषसमासो द्वावपि स्वीक्रियते। बहुव्रीहि समासेन आकारस्य दीर्घस्य तत्पुरुषेण ऐच् इति प्रत्याहारान्तर्गत दीर्घैकार दीर्घौकारयोश्च ग्रहणं भवति। एतेषामेव ऊर्ध्वसंज्ञा एते एव द्विमात्र त्रिमात्र चतुर्मात्राणां स्थानिनाम् आदेशाः भवन्ति इति सर्वं सुस्थं भवति। पूर्वपक्षी पुनः शङ्कते तपरस्तत्कालस्य इति सूत्रे बहुव्रीहि समासाश्रयणम् उचितमेव किन्तु पंचमी तत्पुरुषः मास्तु तात्परः तपरः इति। यदि पंचमी तत्पुरुषोऽपि स्वीक्रियते रुदोरपिति सूत्रे दोषः प्रसज्येत। ऋत् च उश्च अनयोः समाहारः रुदु तस्मात् रुदोः सौत्रं पुंस्त्वं रुवर्णान्तात् उवर्णान्तात् अप् स्यादिति सूत्रार्थः। अत्र रुत् इति तपरकरणात् परः उकारः तेन पंचमी समासाश्रयणे ह्रस्वान्तानां यूस्तु इत्यादि धातूनामेव ग्रहणं भवति न तु दीर्घान्तानां पूलु इत्यादीनां। तथा च यवः स्तवः इत्येव सिद्ध्यति न तु लवः पवः इत्यादि इति चेत् तथा न। रुदोरपिति सूत्रे तप्रकरणं नास्ति। ऋत् च उच्चेति किन्तु अयं दकारः ऋद् च उश्चेति रुदोः। दकारस्य किं प्रयोजनमिति पृच्छ्यते चेत्
यदि पंचमी तत्पुरुषः नास्ति तर्हि तकारस्यापि प्रयोजनं नास्ति। यद्यसन्देहार्थः तकारः दकारोऽपि तादृश एव। अथ मुखसुखार्थः तर्हि दकारोऽपि तादृशः। एवञ्च व्यक्तिपक्षे गुणाः भेदकाः इति पक्षे आकारेण दीर्घे विद्यमानानाम् इतरेषां ग्रहणे अप्राप्ते सवर्णग्रहणार्थं गुणाः अभेदकाः इति पक्षे त्रिमात्रचतुर्मात्राणां स्थानिनां त्रिमात्रचतुर्मात्रा आदेशाः न भवन्ति इति बोधनार्थञ्च वृद्धिरादेचिति सूत्रे तपरकरणम् आवश्यकमिति सिद्धान्तः अत्र भाष्यकारेण क्रियते।